महालक्ष्म्यै नमो नमः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शंखचक्र गदाहस्ते महालक्ष्मी நமோஸ்துதே என்று இதோ அந்த பத்மாவதி தாயாரை சேவித்துக் கொள்வோம். திருச்சானூரிலிருந்து நேரடி ஒளிபரப்பில். பக்தர்களே, பாஞ்சராத்திர ஆகம விதிமுறைப்படி முதலில் சங்கல்ப மந்திரம், பின்பு சேன நாயக்கரான விஸ்வக் சேனலின் ஆராதனை, சுத்தி புண்ணியாக வாச்சனத்துடன் இந்த திரு கல்யாண வைபவம் ஆரம்பமாக உள்ளது. எந்த புருஷன் தினமும் துளசியினால் சாலிகிராம பூஜை செய்கிறானோ அவன் தன் குலங்களுடன் மோட்சத்தை அடைகிறான் என்கிறார் ஸ்ரீ கிருஷ்ணாமர்த்த கிரந்தத்தில் ஆச்சாரியர் ஸ்ரீமத்வர். புருஷர்கள் துளசியால் அர்ச்சனையும் ஸ்திரீகளுக்கு நித்திய துளசி பூஜையும் விசேஷம் தர்மமாகும் என்று கூறுகிறார். ஏன் தெரியுமா? இந்த துளசி பிருந்தாவனத்தில் லக்ஷ்மி தேவி ஸ்வரூபம் என்று நாம் தினமும் அந்த துளசியை பூஜிக்கின்றோம் அல்லவா வீட்டில். அதேபோல் அந்த பத்மாவதி தாயாரை இதோ தங்க சிம்மாசனத்திலே வீற்றிருக்கிறாள். தரிசிப்போம். பூ மாலையாலும் மாலையாலும் அலங்கரித்து கொண்டு தங்க சிம்மாசனத்திலே ஸ்ரீனிவாச எம்பெருமானை கரம் பிடிப்பதற்காக இந்த மகாலட்சுமி பத்மாவதி தாயார் வீற்றிருக்கிறாள் தங்க சிம்மாசனத்திலே. உலகில் உள்ள பொருளுக்கு சமமான மற்றொரு பொருள் உண்டு. ஆனால் எல்லா பொருள்களுக்கும் மேலானது துளசி தலம். இதற்கு சமமானது, அதாவது பகவானுக்கு பிரியமானது வேறு ஒன்றும் இல்லையாம். துளாஸ்யதி நாசயதி. शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतो गम्रनो यत्ते पवित्रमर्चिषि अग्ने विदधमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवा वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयज्ञस्यामपदयोरयीनां वैश्वानरो रश्मिभिर्मा पुनादो
वातः प्राणेने शिरोमयो भोः या वा पृथिवी पयसा पयोभिः तदावरे यज्ञे मा पुनीताम् बृहद्भिः स्रवितस्त्रिभिः परिशिष्टैरेव वन्नभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमाने दध्येति ऋषिभिः संभृतकं रसम् सर्वकं सपूतमश्नाति स्वदितं मातरिश्वनाम् पावमानेर्य अध्येति ऋषिभिः संभृतकं रसम् तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधुदकं पावमाने स्वस्ययनेः सुदुघा हि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणे श्रुमृतको हितं पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवैः समाभृताः पावमाने स्वस्त्ययनेः सुदुघा हि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणे श्रुमृतको हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रम् शतोद्यामकं हिरण्मयम् येन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्सुनीति सहमा पुनातो सोमस्वस्त्या वरुणः समीक्ष्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भूद्भुवः सुवः तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तद्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 यावती वै पृथिवी तस्यै यमः आधिपत्यमित्याधिपत्यं परितीयायाः वै यमं देवगजनमिति देवाजनम् अस्याः अनिर्याच्येत्यनिर्याच्याग्निं चिनुते यमायायेनं सः चिनुते अपेति हिता इति यद्यवसाययतीत्यधि अवसाययति यमं एव देवयजनमिति देवायजनम् अस्यै निर्याच्छेति नियाच्य आत्मनेः अग्निं चिनुते इष्वग्रेणेतिषु अग्रेण वै अस्याः अनामृतमित्यनामृतम् इति छन्दः नाविन्दन्ने ते देवाः एतत् यजुः अपश्यन् अपेति इता इति यत् एतेन अध्यवसाययतीत्यधि अवसाययति अनामृतगित्यनामृतेः एवाग्निं चिनुतेः उदिति हन्ति गते देवास्याः अमेढ्यं तद् अवेति अन्ते अपः अवेति उक्षति शान्तिः सिगताः नीति वपदीयते वै अग्नेः वैश्वानरस्य रूपं रूपेण एव वैश्वानरम् अवेति रुन्धे ऊषान् नीति वपति पुष्टिः वै एरा प्रजननमिति प्राजननम् यद् ऊषाः पुष्ट्याम् एव प्रजनन इति प्राजनने अग्निं चिनुते अथो इति संज्ञान इति संज्ञाने एव संज्ञानमिति
ज्ञानं हि एतत् प्रसूनां यत् ऊषाः द्यावा पृथिवी इति द्यावा पृथिवी सः आस्ताहं चेति वियति इति वियति अब्रूताहम् अस्तु देवानौः सः यज्ञं इति यत् अमुष्याः यज्ञं आसीत् तत् अस्याम् अदधाते ऊषाः अभवन् यत् अस्याः यज्ञम् आसीत् तत् अमुष्याम् अदधात् तत् अधः चन्द्रमसि कृष्णम् ऊषान् निवपन्निति निवपन् अधः ध्यायेत् द्यावा पृथिव्योरिति द्यावा पृथिव्योः एव यज्ञे अग्निं चिनुते अयं सः अग्निः इति विश्वामित्रस्येति विश्वामित्रस्य उक्तमिति सोक्तं भवति एतेन वै विश्वामित्रकिति विश्वामित्रः अग्नेः प्रियं धाम अवेति अरुन्धाग्नेः एव एतेन प्रियं धाम अवेति रुन्धेः छन्दोभिर्छन्दःभिः वै देवाः सुवर्गमिति सुवहाकं लोकम् आयन् ततः प्राचीः उवेति दधाति चत्वारि छन्दागंसि छन्दोभिर्छन्दःभिः एव तद् यजमानः सुवर्गमिति सुवहाकम् लोकम् एति तेषाम् सुवर्गमिति सुवहाकम् लोकम् यताम् यशः समिति अवलीयन्त ते द्वे इति पुरस्तात् समेचि इति उवेति अदशता द्वे इति पश्चात् समेचि इति ताभिः वै ते दिशः अद्रगम्हन् यत् द्वे इति पुरस्तात् समीचि इति उपदधातीत्युपदधाति द्वे इति पश्चात् समीचि इति दिशाम् धृत्या इति धृत्यैः अथ यदि पशवः वै छन्दागुंसि पशून् एव अस्मै समीचः दधाति अष्टौ उपेति दधाति अष्टाक्षरे त्यष्टा अक्षराः गायत्री गायत्राः अग्निः यावान् एव अग्निः तां चिनुते अष्टौ उपेति दधाति अष्टाक्षरे त्यष्टा अक्षराः गायत्री गायत्री सुवर्गमिति सुवहाकं लोकम् अंजसा वेदा सुवर्गस्य सुवहाकस्य लोकस्य प्रज्ञात्या इति प्राज्ञात्रिः त्रयोदशेति त्रयः दशा लोकं प्रणा इति लोकं प्रणाः वेति दधाति एकविकंसतिरित्येकविकंसतिः समिति पद्यन्ते प्रतिष्ठेति प्रतिष्ठा वै एकविकंस इत्येकविकंसा प्रतिष्ठेति प्रतिष्ठा गारः पत्य इति गारः पत्यः एकविकंसस्येत्येकविकंसस्य एव प्रतिष्ठेति प्रतिष्ठां गारः पत्यमिति गारः पत्यम् अनुप्रतिष्ठति प्रतीति अग्निं शिख्यानः तिष्ठति यः एवं वेद पञ्चतिथिकमिति पञ्चतिथिकं चिन्विता धवं चिन्वानः पाङ्क्तः यज्ञः पाङ्क्ताः पशवः यज्ञम् एव पशून् अवेति रुन्धे त्रिशितिकमिति त्रिशितिकं चिन्विता द्वितीयं चिन्वानः त्रयः इमे लोकाः येषु एव लोकेषु तिष्ठति एकतिथिकमित्येकतिथिकं चिन्विता तृतीयं चिन्वानः एकधेत्येकधा वै सुवर्गैः सुवहाकः लोकः एकवृतेत्येकावृता एव सुवर्गमिति सुवहाकः लोकं येति पुरुषेण अभीति ऊहति तस्मात् माघुंसेन अस्ति छन्नं न दुश्चर्मे ऋतुः चर्मा भवति यः एवं वेद पञ्चतिथयः भवन्ति पञ्चभिर्ति पञ्चभिः पुरुषैः अभीति ऊहति दशा समिति वद्यन्ते दशा अक्षरे दशा अक्षराः विराडिति विराट् अन्नं विराडिति विराट् विराजीति विराजी एव अन्नाद्यैत्यन्नाद्ये प्रतिष्ठति विधि वै एतौ द्विषाते इति यः च पुरा अग्निः यः च मुखायाम् इति चतस्रभिरिति चतस्रभिः समिति चत्वारि छन्दागंसे खलु वै अग्नेः प्रियातनोः प्रिया एव येनौ तनुवा समिति सास्ति समिति इदम् इति आह तस्मात् ब्रह्मणा क्षत्रं समिति
इति येति यत् संयुप्येति संयुप्य विहरतीति विहरति तस्मात् ब्रह्मणा क्षत्रं वीति येति ऋतुभिरित्यर्थोभिः इति वै एतौ द्विषाते इति यः च पुरा अग्निः यः च उखायाः समिति इकम् इति चरसेभिः साम्निदेवपति चत्वारि छन्दागुंसि खलु वै अग्नेः प्रिया तनोः प्रियया येनौ तनुवा समिति सात्ति समिति इदम् इति आह तस्मात् ब्रह्मणा क्षत्रं समिति येति यत् संयुप्येति संयुप्य विहरतीति विहरति तस्मात् ब्रह्मणा क्षत्रं वीति येति ऋतुभिरित्यर्थोभिः वै एतं वीक्षयन्ति सः ऋतुभिरित्यर्थोभिः एव विमुच्य इति विमुच्यः माता इवा पुत्रं पृथिवी पुरेष्यं इति आह ऋतुभिरित्यर्थोभिः एव येनं वीक्षयित्वा ऋतुभिरित्यर्थोभिः वीति मुच्यते वैश्वानर्या शिक्यं येति दत्ते स्वदयति एव येन ते कृष्णाः तिस्रा दुषभक्वा इति दुषभक्वाः भवन्ति निर्विद्या इति निवृत्तिः वै एतते भागते यद्विभागा हेयं यते दुषाः निर्वृत्या इति निवृत्तिः रूपं कृष्णां रूपेण एव निर्वृतिमिति निवृत्तिं निरवदयत इति निः अवदयते इमां दिशं यन्ति एषा वै निर्वृत्या इति निवृत्तिः दिगस्वायाम् एव दिशि निर्वृतिमिति निवृत्तिः निरवदगत इति निः अवदगते स्वागत इति स्वागते गिरिणे उपेति राधे प्रतरगति प्रातरे एतते वै निर्वृत्या इति निवृत्याः आयतनमित्या आयतनं स्वे एव आयतनगित्या आयतने निर्वृतिमिति निरवदयत इति निः अवदयते शिक्यम् अभि उपेति ददाति निरृत इति नैरृतः वै पाशः साक्षादिति साक्षात् एव येनं निर्वृतिपाशादिति निर्वृतिपाशात् मुञ्चति तिस्रः उपेति ददाति त्रेधा विहितगिति त्रेधा विहितः वै पुरुषः यावान् एव पुरुषः तस्मात् निर्वृतिमिति निवृत्तिम् अवेति जगतेः पराजीः उपेति दधाति पराजीम् एव अस्मात् निर्वृतिमिति निवृत्तिम् प्रेति नुदते अप्रतीक्षमित्यप्रतीक्षं येति यन्ति निर्वृत्या इति निवृत्याः अन्तर्हित्या इत्यर्थः वेति तिष्ठन्ते मेध्यत्वा येति मेध्यात्वायार्हवत्यमिति गार्हवत्याहोमेति तिष्ठन्ते लोक इति निर्वृति लोके एवाचरित्वा पूताः देवलोकमिति देवालोकम् उपावर्तन्त इत्युपा आवर्तन्ते एकया उपेति तिष्ठन्ते एकधेत्येकाधा एव यजमाने वीर्यं दधति निवेशन इति निवेशनः सङ्गमन इति संगमनः वसूनाम् इति आह वै वसवः वसो प्रसयेति प्राजयाः एव येनं वसुभिरिति वसुभिः समिति अर्थयन्ति पुरुषमात्रेणेति पुरुषमात्रेण वीति मिमितेः यज्ञेन वै पुरुषः संमितः यज्ञपरुषेण यज्ञपरुषा एव येनं वीति मिमिते यावान् पुरुषः तावान् भवति तावत् वै पुरुषे वीर्यं वीर्येण एव येनं वीति मिमिते पक्षी भवति न हि अपक्षः पतितम् अर्हति अरज्ञाः पक्षौ दाघीयागुंसौ भवतः तस्मात् पक्षप्रभयागुंसीति पक्षा प्रवयागुंसे वयागुंसि व्याममात्राविति व्याममात्रौ पक्षौ च पुच्छं च भवति एतावत् वै पुरुषे वीर्यं वीर्यसंमित इति वीर्यसंमितः वेणुना वीति मिमिते
आग्नेयः वै वेणुः यजुषा युनक्ति यजुषा कृषति व्यावर्त्या इति वि आवर्त्यै षट्कवेनेति षट् कवेन कृषति षट् वै ऋतवः एवायेनः कृषति यदि द्वादशकवेनेति द्वादश कवेन संवत्सरेणेति संवत्सरेण एवायं वै अग्नेः अजिदाहादित्यति दाहात् अभिभेते सा एतते द्विगुणमिति द्विगुणम् अपश्यते चाकृष्टं च ततः वै इमां न अतीति अदहते यदि कृष्टं च अकृष्टं च भवति अस्याः अनतिदाहायेत्यनतिदाहायाद्विगुणमिति द्विगुणं तु वै अग्निम् उद्यन्तमित्युतो यन्तम् अर्हति इति आहो यदि कृष्टं च अकृष्टं च भवति अस्याः अनतिदाहायेत्यनतिदाहाय भवति अग्नेः उद्यत्यागित्युदयते एतावन्तः वै वसवः द्विपाद इति द्विपादः च चतुष्पाद इति चतुःपादः च तान् यत् प्राचः उत्सृजेदित्युते सृजेते रुद्राय अपीति दध्याते यते दक्षिणा पितृभ्यः इति पितृभ्यः नीति ध्रुवेते यते प्रतीचः रक्षाकुंसि हन्योः उदितः उदिति सृजति एषा वै देवमनुष्याणामिति देवमनुष्याणां शान्तादिके देवाजेनाने अनु उदिति सृजति अथो इति खलु इमां दिशम् उदिति सृजति असौ वै आदित्यः प्राण इति प्राणः प्राणमिति प्राणम् एवायेनान् अनु उदिति सृजति दक्षिणा पर्यावर्तन्त इति पर्यावर्तन्ते स्वम् एव वीर्यम् अन्विति पर्यावर्तन्त इति पर्यावर्तन्ते तस्मात् दक्षिणः अर्थः आत्मनः वीर्यावर्तर इति वीर्यावतरः अथो आदित्यस्य एव आवृतमित्यावृतौ अन्विति पर्यावर्तन्त इति पर्यावर्तन्ते तस्मात् पराञ्चः वसवः वीति तिष्ठन्ते प्रत्यञ्चः येति वर्तन्ते तिस्रस्तिस्र इति तिस्रः तिस्रः सीताः महालक्ष्म्यै नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 நமோ நமः என்று இதோ இந்த பத்மாவதி தாயாரினுடைய திருக்கல்யாண மகோத்சவத்திலே இப்பொழுது நாம் செவித்து கொண்டிருப்பது மகா சங்கல்பம் கன்னிகாதானம். பக்தர்களே, தேவதைகளும் ராட்சசர்களும் அமிர்தத்திற்காக பார்க்கடலை கடையும் பொழுது தன்வந்திரி பகவான் ಚತುರ್ಭುಜ ರೂಪಿಯಾಯ್ ಪೀತಾಂಬರಧಾರಿಯಾಯ್ ஸ்ரீவத்ஸ்த கௌஸ்துப மாலதாரியாய் பிரசன்ன வதனாராய் தங்க கலசத்திலே அமிர்தத்தை ஏந்தி அவதாரம் செய்தார். அப்படி அந்த சமயம் புண்டரீகாட்சனான பக்த வத்சலனான பகவானின் கண்ணில் இருந்து ஆனந்த கண்ணீர் தோன்றியதாம். பகவானுக்கு अवरुद्ध्या इत्यवरुद्धिः अन्नस्यान्नस्येत्यन्नस्य अन्नस्यावभति अन्नस्यान्नस्येत्यन्नस्य अन्नस्य अवरुद्ध्या इत्यवरुद्धिः कृष्टे वभति कृष्टे हि ओषधयः प्रतिष्ठन्तीति प्रतिष्ठन्ति अनुशीतमित्यनुशीतम् वपति प्रजात्या इति प्राजात्यै द्वादशस्मिति द्वादशसु सीतासु वपति द्वादशा मासाः संवत्सर इति संवत्सरः संवत्सरेणेति संवत्सरेण एव अस्मै अन्नं वचति यत् अग्निजिदित्यग्निजिदे अनवरुद्धस्येत्यनवरुद्धस्य अस्नीयात् अवरुद्धेनेत्यवरुद्धेन वीति रुद्धेत ये वनस्पतीनां फलग्रहय इति फलग्रहयः तान् इद्मे अभिप्रेति उक्षेत् अनवरुद्धस्येत्यन
अनवरुद्धस्य अवरुद्ध्या इत्यवरुद्धेः दिग्भ्यैति दिग्भ्यः लोष्टान् समिति अस्यति दिशाम् एव वीर्यम् अवरुध्येत्यवरुद्ध्या दिशाम् वीर्ये अग्निं चिनुते यं द्विष्यात् यत्र सः स्यात् तस्यै दिशः लोष्टं येति हरेते इषम् ऊर्जम् अहम् इतः येति ददे इति इषम् एव ऊर्जम् तस्यै ततः अवेति रुन्धेः क्षोदुकः भवति यः तस्याम् दिशि भवति उत्तरवेदिमित्युत्तरवेदीम् उपेति वपति उत्तरवेद्यामित्युत्तरवेद्याम् हि अग्निः चीयते अथो इति वसवः वै उत्तरवेदिरित्युत्तरवेदिः पशून् एव अवेति रुन्धे अथो इति यज्ञपरुष इति यज्ञपरुषः अनन्तरित्या इत्यनन्तः इत्ययि अग्ने तव श्रवः वयः इति सिकताः नीति भवति एतत् वै अग्नेः वैश्वानरस्य सूक्तमिति सूक्तम् सूक्तेनेति सूक्तेन एव वैश्वानरम् अवेति रुन्धेः षट्भिरिति षट्भिः नीति भवति षट् वै ऋतवः संवत्सर इति संवत्सरः संवत्सर इति संवत्सरः अग्निः वैश्वानरः साक्षादिति साक्षात् एव वैश्वानरम् अवेति रुन्धे समुद्रं वै नाम एतत् छन्दः समुद्रम् अन्विति प्रजा इति प्रजाः प्रेति जायन्ते यत् एतेन सिकताः निवपतीति निवपति प्रजानामिति प्रजानां प्रजननायेति प्रजननाय इन्द्रः वृत्राय वज्रं प्रेति अहरत् सः त्रेधा वीति अभवत् स्याः तृतीयां रथः तृतीयां योगः तृतीयां ये अन्तःसरा इत्यन्तः सराः अशीर्यन्ताः शर्कराः अभवन् तत् शर्कराणां शर्करत्वमिति शर्करत्वं वज्रः वै शर्कराः पशुः अग्निः यत् शर्कराभिः अग्निं परिमिनोतीति परिमिनोति वज्रेण एव अस्मै पशून् परीति गृह्णाति तस्मात् वज्रेण पशवः परिगृहीता इति परिगृहीताः तस्मात् स्थेयान् अस्थेयसः न उपेति हरते त्रिसप्ताभिरिति त्रिसप्ताभिः पशुकामस्येति पशुकामस्य परीति मिनुयात् सप्ता वै शीर्षण्याः प्राणा इति प्राणाः प्राणा इति प्राणाः पशवः प्राणैरिति प्राणैः एव अस्मै पशून् अवेति रुन्धे त्रिनवाभिरिति त्रिनवाभिः भ्रातृव्यवतैति भ्रातृव्यावतः त्रिव्रतमिति त्रिव्रतम् एव वज्रं संभृत्येति संभृत्य भ्रातृव्याय प्रेति हरति तृत्यैः अपरिमिताभिरित्यपरिमिताभिः परीति विनुयात् अपरिमितस्येत्यपरिमितस्य अवरुद्ध्या इत्यवरुद्धेः यं कामयेत पशुः स्यात् इति अपरिमित्येत्यपरिमित्य तस्य शर्कराः सिकताः वीति ऊहेत् अपरिगृहीत इत्यपरिगृहीते एव अस्या विशोचिनौ रेतः परेति सिञ्चति अपशुः एव भवति यं कामयेत पशुपान् इति पशुपान् स्यात् इति परिमित्येति परिमित्य तस्य शर्कराः सिकताः वीति ऊहेत् परिगृहीत इति परिगृहीते एव समीचीनं रेतः सिञ्चति पशुपान् इति पशुपान् एव भवति सौम्या वीति ऊहति सोमः वै रेतोधा इति रेतः धाः रेतः गायत्र्या ब्राह्मणस्य गायत्रः हि ब्राह्मणः दृष्टुभा राजन्यस्य द्रष्टुभः हि राजन्यः संयमिति
यं बृहस्पत्यां मेधान उपेति अनमते सह अग्निं प्रेति अविशते सह अग्नेः रूपं कृत्वा उदिति आयता सह अश्वं प्रेति अविशते सह अश्वस्य सभ इत्यवान्तरसभः अभवत् यद् अश्वम् आक्रमयतीत्या क्रमयति यः एव मेधः अश्वं प्रेति अविशते तम् एव अवेति रुन्धे प्रजापतिनेति प्रजापतिनः अग्निः चेतव्यः इति आहुः प्राजापत्यैरि प्राजापत्यः अश्वः यत् अश्वम् आक्रमयतीत्या क्रमयति प्रजापतिनेति प्रजापतिनः एव अग्निम् चिनुते पुष्करपर्णमिति पुष्करपर्णम् उपेति दधाति योनिः वै अग्नेः पुष्करपर्णमिति पुष्करपर्णं स योनिमिति सा योनिम् एव अग्निं चिनुते अपां पृष्ठम् असि इति उपेति दधाति अपां वै एतत् पृष्ठं यत् पुष्करपर्णमिति पुष्करपर्णम् रूपेण एव येन उपेति दधाति ब्रह्मज्ञानम् इति रुक्मम् उपेति दधाति ब्रह्ममुखा इति ब्रह्ममुखः वै प्रजापतिरिति प्रजापतिः प्रजा इति प्रजाः यजमानः दृश्यते ब्रह्मज्ञानम् इति आह तस्मात् ब्राह्मणः मुख्यः भवति यः एवं वेद ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति न पृथिव्या अन्तरिक्षे न दिवि अग्निः चेतव्यः इति यत् पृथिव्यां चिन्विता पृथिवीं शुचा अर्पयेत् सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिक्ये शरण्ये त्र्यंबके தேவி மகாலட்சுமி நமோஸ்துதே என்று இதோ இந்த பத்மாவதி தாயாரினுடைய திருக்கல்யாண மகோத்சவத்திலே இப்பொழுது நாம் சேவித்துக் கொண்டிருப்பது மாங்கல்ய தாரணம். இதோ அந்த மாங்கல்யத்தை முதலில் மங்கள் நீரில் சுத்தி பண்ணி அர்க்யம் பாத்தியம் போன்ற ஷோடச உபச்சாரங்களை செய்த பின்பு அந்த மகாலட்சுமி பத்மாவதி தாயாருக்கு சமர்ப்பிப்பார் அர்ச்சகர் சுவாமி. விஷ்ணுவை உன்னுடைய மனைவியையும் ஒரு ராட்சசனை அபகரித்து நீ கஷ்டப்படுவாய் என்றும் உன் சிஷ்யர்கள் போல் அஸ்வினி தேவதைகள் குரங்கு ரூபத்தில் வந்து என்னை ஏமாற்றியதால் அந்த குரங்குகளின் நட்பே உனக்கு இருக்கட்டும் என்றும் சாபம் கொடுத்தாளாம். பின்னர் வனத்திற்கு சென்று கடு தபஸ் செய்கிறாள். பகவானை சபிப்பதற்காக மனம் நொந்தாள். உலக விஷயங்களையெல்லாம் வென்று தன் தேகம் கட்டளையாய் போகும்படி உக்கிரமான தபஸ் செய்கிறாள். தன் சரீரத்தை தியாகமும் செய்கிறாள். அங்கிருந்த தபஸ்விகள் அந்த சாம்பலினால் ஒரு மேடையை கட்டினார்களாம். அதுவே பிருந்தாவனம் ஆயிற்று. இவள் உயிர் தியாகம் செய்த இடமே கோவர்தன பர்வத்தில் இருக்கும் பிருந்தாவனம் என்னும் இடம். அது கிருஷ்ணனுக்கு மிக பிரியமான இடம். எனவே ஸ்ரீ கிருஷ்ணர் என்றும் வசிக்கும் இடமான துளசியை பிருந்தாவனத்தில் வைத்து பூஜிக்கும் பழக்கம் வந்துள்ளது. பக்தர்களே, சிவ புராணத்திலும் சரி பத்ம புராணத்திலும் சரி இந்த கதை உள்ளது. அதாவது பிருந்தை தன் தேகத்தை யோக சக்தியால் சாம்பல் ஆக்கினாள் அல்லவா, அந்த சாம்பலில் இருந்து துளசி தாத்ரி மாலதி செடிகள் தோன்றின. அவற்றில் துளசி நெல்லி இரண்டும் ஸ்ரீ ஹரியின் பிரீத்திக்கு உகந்தது. அதிலும் துளசியை விஷ்ணு பிரியமுடன் ஸ்வீகரிக்கிறான். இந்த பிருந்தத்தை தான் பிருந்தாவனம். இப்படி துளசி பிருந்தா இருவரும் பகவத் பக்தர்கள் என்று அறிய வேண்டும். ஒரு ஸ்தல புராணத்தில் துளசி வீட்டில் இருவரின் பிரேமைக்கு ஒரு கதை உள்ளதாம். என்ன தெரியுமா? அந்த கதை, துளசி ஒரு ஏழை பிராமணின் மகள். அவள் வீட்டிலேயே கணவனாக அடைய வேண்டும் என்று இருந்தாள். அவள் தந்தை அவளது வேறு ஒருவருக்கு மனம் பேச அதை அவள் மறுத்தாளாம். கோபம் கொண்ட தந்தை அவளை வெளியே அனுப்ப துளசி சென்று பாண்டுரங்களை தஞ்சம் அடைந்தாளாம். இதோ மாங்கல்யத்தை சமர்ப்பிக்கிறார் அர்ச்சகர் சுவாமி.
చెప్పి పంపినట్టివాడు చేరి ఇంటికి రాడటే ఇప్పుడింత విరహాన నేల పోరలేవే అలమేలు మంగవు అలమేలు మంగవు అలమేలు మంగవు నిన్నాతడేమి ఎరగడా ఎలమిని ఎడతాతడు ఇచ్చకుడే
ॐ तोष्णीं उपेति दधाति नाहि इमे इति यजुषा आप्तुम् अर्हति दक्षिणां काष्पर्यमयीमिति काष्पर्यामयीम् उत्तरामित्युत्तराहम् औदुम्बरीं तस्मात् अस्याः असौ उत्तरेत्युत्तराः आज्यस्य पूर्णां काष्पर्यमयीमिति काष्मर्यामये वज्रः वै आज्यं वज्रः काष्पर्यः वज्रेण एव यज्ञस्य दक्षिणतः रक्षाकुंसि अपेति हन्ति दध्नाः पूर्णाम् औदुम्बरीं पशवः वै दधि ऊर्क उदुम्बरः पशुषु एव उपेति दधाति पूर्णे इति एव ऊर्जं दधाति पूर्णे इति उपेति दधाति पूर्णे इति एव येन अमुष्मिन् लोके उपेति तिष्ठेते इति विराजेति विराजे अग्निः चेतव्यः इति आहुः शुक वै विराट् इति विराट यत् सृजौ वदधातीत्युपदधाति विराजीति विराजे एव अग्निं चिनुते यज्ञमुखे यज्ञमुख इति यज्ञमुखे यज्ञमुखे वै क्रियमाणे यज्ञं रक्षाकुंसि जिघाकुं सन्ति यज्ञमुखमिति यज्ञमुख रुक्मः यद् रुक्मं व्याघारयतीति वि आघारयति यज्ञमुखादिति मुखात् एव रक्षाकुंसि अपेति हन्ति पञ्चभिरिति पञ्चाभिः व्याघारयतीति वि आघारयति पान्तः यज्ञः यावान् एव यज्ञः तस्मात् रक्षाकुंसि अपेति हन्ति अक्ष्णया व्याघारयतीति वि आघारयति तस्मात् अक्ष्णया पशवः अङ्गानि प्रेति हरन्ति प्रतिष्ठित्या इति प्रतिष्ठित्यैः दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तमै शीर्षण्या प्राणाः प्राणादीक्षा प्राणिरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విటీలు పూని బంగారు చేది విటీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విటీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు వీవా రంగైన విల్జామరలు వీవా మాంగల్యలీల సొంపగు జవరాలు మాంగల్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగ ఈ
పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ.
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।